अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। अद्य प्रभृति अर्थात् एप्रिल मासस्य प्रथमदिनाङ्कतः देशस्य ऐषमः वित्तीयवर्षस्य शुभारम्भः भवति। एषः वित्तीयवर्षः आर्थिकविकासदृष्ट्या महत्त्वपूर्णः भवति, यतोहि एतस्मात् दिनात् एव देशस्य विकासपत्रस्य गणना समारभते। तावत् अद्य प्रभृति देशे नवकरव्यवस्था अपि प्रवर्तते। एतदनु 12 लक्षरूप्यकाणि यावत् वस्तुसेवाकरप्रदाने शैथिल्यं प्रदत्तं गतम् अस्ति। तत्रैव केन्द्रप्रशासनस्य एकीकृतसेवानिवृत्तियोजना अपि अद्य प्रभृति एव समारभते। चिली देशस्य राष्ट्रपतिः बोरिक फॉन्ट इत्येषः 5 दिनात्मिकीं यात्राम् उद्दिश्य भारतं सम्प्राप्तः। असौ अद्य मध्याह्ने प्रधानमन्त्रिणा नरेन्द्र मोदी इत्यनेन समं भारत-चिलीति देशयोः सम्बन्धानां विषये चर्चां कुर्यात्। अत्रान्तरे अनेकेषु महत्त्वपूर्णेषु सन्धिपत्रेषु हस्ताक्षराणि अपि भविष्यन्ति इति अनुमीयते। तत्रैव बोरिक फॉन्ट इत्येषः राष्ट्रपतिपदासीनां द्रौपदी मुर्मू वर्यामपि मेलिष्यति। तदीयसम्माने राष्ट्रपतिः भोजस्य आयोजनं करिष्यति। अवधेयं यत् राष्ट्रपतिः बोरिक इत्येषः उच्चस्तरीयप्रतिनिधिमण्डलेन सहकृतः अस्ति, यत्र मन्त्रिणः, सांसदाः, व्यापारिसङ्घः अथ भारत-चिली सांस्कृतिकसम्बन्धैः सम्बद्धाः प्रमुखाः चिली नागरिकाः सम्मिलिताः सन्ति। राष्ट्रपतित्वेन तदीया एषा प्रथमा भारतयात्रा अस्ति। अत्रान्तरे राष्ट्रपतिः बोरिक इत्येषः आगरा, मुम्बई, बेङ्गलूरु नगराणि अपि गमिष्यति। नीदरलैंड देशस्य विदेशमन्त्री कैस्पर वेल्डकैम्प इत्येषः दिल्ल्यां विदेशमन्त्रिणं डॉक्टर एस जयशंकरं मिलितवान्। अत्रान्तरे नेतृद्वयेन व्यापार, निवेश, नवाचार, जल, कृषि, स्वास्थ्य, सुरक्षा सहितेषु अनेकेषु द्विपक्षीय सहयोगपरकेषु विषयेषु चर्चा कृता। अत्रान्तरे डॉक्टर जयशंकरः वैश्विक रणनैतिक घटनाक्रमाणां बहुध्रुवीय महत्त्वस्यापि उल्लेखं कृतवान्। तावत् विदेशमन्त्रालयेन कथितं यत् नीदरलैंड देशस्य विदेशमन्त्रिणः अनेन यात्रामाध्यमेन भारत-नीदरलैंड मध्ये सम्बन्धाः इतोपि सुदृढाः भविष्यन्ति। केन्द्रीय गृहमन्त्री अमित शाहः गतदिने हरियाणा राज्यस्य हिसार स्थिते अगरोहा स्थले महाराजा अग्रसेन मेडिकल कॉलेज इति चिकित्सा महाविद्यालये अनेकासां विकासकार्याणाम् उद्घाटनं कृतवान्। सममेव गृहमन्त्री चिकित्सा महाविद्यालये पीजी हॉस्टल इत्येतस्य आवाससौविध्यस्य निर्माणाय शिलान्यासम् अथ महाविद्यालय परिसरे अत्याधुनिकसुविधासंवलितानाम् आपच्चिकित्सासुविधानाम् उद्घाटनमपि विहितवान्। तत्रैव गृहमन्त्रिणः अमितशाहस्य उपस्थितौ महाराजाग्रसेनस्य 800 किलोग्रां भारयुतायाः प्रतिमायाः अनावरणमपि सञ्जातम्। अत्रावसरे केन्द्रीय गृहमन्त्री अमितशाहः उक्तवान् यत् हरियाणा राज्येन देशस्य परम्परा, संस्कृतेः च समुन्नत्यर्थं कार्यं कृतम् अस्ति। कार्यक्रमं सम्बोधयन् गृहमन्त्री अमितशाहः एतदपि उक्तवान् यत् अग्रसेनवर्यः अद्भुतः शासकः अवर्तत। समेषां कल्याणमार्गः तेन प्रशस्तीकृतः। प्रधानमन्त्री नरेन्द्र मोदी अपि तम् एव मार्गम् आश्रित्य अग्रे वर्धते। महाभारत काल से आज तक अग्रसेन जी एक अनूठे प्रकार के शासक रहे। उस जमाने में लगभग 5300 साल पहले मेरे शहर में जो आता है वो आते ही लखपति होगा और आते ही महल को प्राप्त करेगा, ऐसी नींव डाली। समृद्धि का इतना सुचारू रूप से राज्य पर बोझ डाले बगैर हर व्यक्ति के कल्याण का रास्ता शायद आज तक किसी ने ना ढूंढा है, ना किसी ने जमीन पर उतारा है। एक प्रकार से आज नरेंद्र मोदी जी भी उसी रास्ते पर आगे बढ़ रहे हैं। उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी उत्तराखंडस्य प्रमुखेषु 4 जनपदेषु हरिद्वार, देहरादून, नैनीताल, ऊधम सिंह नगर इत्येतेषु 15 स्थानानां नाम परिवर्तनपरं घोषणां कृतवान्।
मुख्यमंत्री एतं निर्णयं जनभावनायाः भारतीयसंस्कृतेः रिक्थस्य च सम्मानरूपं संसूचितवान्, येन जनाः महापुरुषैः प्रेरणाम् आप्नुयुः अथ भारतीयसंस्कृतेः संरक्षणे योगदानं कर्तुं शक्नुयुः। हरिद्वार जनपदस्य भगवानपुर प्रखण्डे औरंगजेबपुर इति नाम्ना व्यवह्रियमाणस्य नगरस्य नाम परिवर्त्य शिवाजीनगरं कृतम्। देहरादून जनपदे अपि अनेकेषां स्थानानां नामानि परिवर्तितानि सन्ति। देहरादून नगर निगम क्षेत्रे मियावाला इत्येतत् नाम अधुना रामजीवाला इति अभवत्। नैनीताल जनपदे नवाबी रोड इत्यस्य नाम अटलमार्गः अथ पञ्चक्कीतः ITI मार्गस्य नाम गुरु गोलवकर मार्गः स्थापितः। तत्रैव ऊधम सिंह नगर इत्यस्य जनपदस्य नगरपञ्चायतस्य सुल्तानपुरपट्टी इति नाम परिवर्त्य कौशल्यापुरी स्थापितम् अस्ति। महाराष्ट्रस्य नागपुरे गतदिने शिवताण्डवस्तोत्र कार्यक्रमस्य आयोजनम् अभवत्। एतस्मिन् कार्यक्रमे राष्ट्रीय स्वयंसेवकसङ्घस्य प्रमुखः डॉक्टर मोहन भागवतः सम्मिलितः अभवत्। कार्यक्रमं सम्बोधयन् डॉक्टर मोहन भागवतः उक्तवान् यत् एतादृशैः आयोजनैः देशस्य मानवसेवायाः च कार्यं भवति। जाने अनजाने कर्म का आचरण करने से भाव भक्ति बनती है और मनुष्य उस ओर जाता है। ऐसा एक सही मोड़ हमारे जीवन को देने वाला ये कार्यक्रम है। कार्यक्रम के नाते इसको प्रतिवर्ष आप करते रहिए, इसकी संख्या बढ़ाते रहिए, लेकिन ये एक दिन का कार्यक्रम नहीं है, ये जीवन भर का आचरण है। इसको ध्यान में रखकर इसको कीजिए और अन्य लोगों से करवाइए। ये बहुत बड़ा मानव सेवा का, देश सेवा का और अपने कल्याण का काम है। एक पंथ में 3 काज साधने वाला ये कार्यक्रम है। मुगल शासकस्य औरंगजेब इत्येतस्य कब्र इति स्थानविशेषम् आलक्ष्य राष्ट्रीय स्वयंसेवक संघ पक्षतः महत्वपूर्णं वक्तव्यं प्रकाशितं गतम्। संघस्य वरिष्ठप्रचारकः सुरेशः भैयाजी जोशी उक्तवान् यत् एतत् प्रकरणम् अनावश्यकम्। एतस्मिन् विवादे समयनाशः अनुचितः अस्ति। सः एतदपि उक्तवान् यत् औरंगजेब इत्येतस्य मृत्युः भारते अभवत्, अत एव तदीयः कब्र इति स्थानविशेषः अत्र अस्ति। भारतं सर्वसमावेशी एकतायाः प्रतीकमस्ति। साम्प्रतं नवरात्र पर्व प्रवर्तमानमस्ति। यद्यपि नवरात्रस्य अद्य तृतीयं दिनं, तथापि भगवत्याः चतुर्थस्वरूपस्य अद्य अर्चना क्रियमाणा अस्ति। वस्तुतः एतस्मिन् क्रमे तृतीयातिथेः क्षयः पञ्चाङ्गेषु वर्णितः, तस्मात् अद्य चैत्रमासस्य शुक्लपक्षस्य चतुर्थी तिथिः अस्ति। अद्य भगवत्याः पाराम्बायाः कूष्माण्डा स्वरूपस्य अर्चना क्रियमाणा अस्ति। अष्टभुजान्विता एषा विभिन्नानि मङ्गलद्योतकानि वस्तूनि धरति। देव्याः एतत् स्वरूपं नः रक्षतात्, सन्मार्गं च प्रदर्शयेत्। जगन्माता जगत्कर्त्री जगदाधार रूपिणी चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधानां हस्तपद्माभ्यां कूष्माण्डा। क्रीडावार्तायाम् IPL इति क्रीडाप्रतियोगितायां हार्दिक पाण्ड्या इत्येतस्य नेतृत्वे मुम्बै इण्डियन्स् इति दलं भव्यं प्रदर्शनं कृतवत्। एतदनु गतदिने क्रीडिते द्वन्द्वे मुम्बै इण्डियन्स् इति दलेन 8 क्रीडकानां हानिपुरस्सरं कोलकाता नाइट राइडर्स् इति दलं पराजितम्। इतः पूर्वं क्रीडिते स्पर्धाद्वये मुम्बै इण्डियन्स् इति दलेन पराजयः एव प्राप्तः आसीत्। तावत् प्रथमं क्रीडता कोलकाता नाइट राइडर्स् इति दलेन केवलं 16,100 धावनाङ्काः एव अर्जिताः आसन्। एतत् लक्ष्यं मुम्बै इण्डियन्स् दलेन सारल्येन एव प्राप्तम्।
अन्ते इदानीं प्रमुखाः वार्ताः। अद्य प्रभृति सञ्जातः नूतनस्य वित्तवर्षस्य आरम्भः। 12 लक्षं यावत् आये करदानं न करणीयं स्यात्। केन्द्रीयकर्मचारिभ्यः अपि प्रवर्तिता भवेत् एकीकृतसेवानिवृत्तिराशि योजना। चिलीति गणराज्यस्य राष्ट्रपतिः बोरिक् फॉन्ट् इत्येषः 5-दिवसीययात्रायां भारतं समागतः। असौ प्रधानमन्त्रिणा नरेन्द्रमोदिना सह भारत-चिली-देशयोः सम्बन्धेषु विविधविषयेषु कुर्यात् चर्चां। महत्त्वपूर्णानां सहमतीनाम् अस्ति आशा। संसदः उभयोः सदनयोः अद्य अभ्युपगतानि भवितुम् अर्हन्ति अनेकानि महत्त्वपूर्णविधेयकानि। त्रिभुवन सहकारी विश्वविद्यालय कोस्टल शिपिंग बिल इत्येते विधेयके समेत्य गोवा विधानसभायाम् अनुसूचित जनजातेः प्रतिनिधित्व संवर्धन सम्बद्धेषु विधेयकेषु भवेत् चर्चा। दिल्ल्यामद्य पुनरपि केजरीवाल आतिशी प्रशासनस्य दोषाः भवेयुः प्रकाशिताः। मद्य स्वास्थ्य परिवहन विभागानां प्रतिवेदनानन्तरं मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा उपस्थापयेत् वायुप्रदूषणपरं भारतस्य महालेखा परीक्षा नियन्त्रकद्वारा प्रकाशितं प्रतिवेदनम्। संयुक्तराज्यामेरिकायां ट्रम्प इत्येतस्य वाणिज्यिककरनीतिकारणेन आरम्भिककाले व्यापारः प्रभावितः। 22,200 दिसम्बर मासस्य अनन्तरं S&P इत्येतस्मिन् अथ नेस्डैक् इत्येतस्मिन् अंकिता महती अपचितिः। एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।